వేద సంస్కృతం బీసీఈ 1500 కన్నా పురాతనమైనది. సంస్కృత భాషను కాపాడుకోవడం మన బాధ్యత. సంస్కృత భాష అభివృద్ధికి మాతో పాటు చేయి కలపండి. అందరం కలిసి సంస్కృత భాషను సామాన్యుల భాషగా చేద్దాం. 95 న్యూస్ నడుం బిగించింది. మరి మీరేటు రండి మాతో పాటు ఈ బృహత్ కార్యక్రమంలో మీరు భాగస్వాములు కండి. మీరు సంప్రదించవలసిన నంబర్ 9912696750. నమస్తే మిత్రాని 95 వార్తావాహిని సంస్కృత కార్యక్రమాయ స్వాగతం సుస్వాగతం. అద్య వయం సంతోషనాత్ సంతుష్యేమ ఇతి విషయం అధికృత్య సంస్కృత భాషాయాం సంతోషస్య విజ్ఞానం సంతోషస్య మాహాత్మ్యం సంతోషం కేన ప్రకారేణ వయం ప్రాప్తుం శక్నుయామ ఇతి విషये కించిత్ చింతయేమ. అత్ర ఏకः నిబంధः अस्ति సంతోష విషये. అయం నిబంధः तत्र अस्माकं जनार्दन हेग्डे इति महोदयेन संस्कृतभारत्याः एकः तत्र संस्थापकेषु अन्यतमः वर्तते. तेन महोदयेन अयं निबन्धः लिखितः. इदानीम् एतं निबन्धं पठित्वा अहं श्रावयितुं प्रयत्नं करोमि. वयं सन्तोषस्य माहात्म्यं ज्ञातुमपि प्रयत्नं कुर्याम. सन्तोषः यदि न स्यात् तर्हि जीवनं निस्सारं स्यात्. मित्राणि, सन्तोषः यदि न स्यात् तर्हि जीवनं निस्सारं स्यात्. सरलसंस्कृतवाक्यमस्ति. मनुष्यः किं वदामः, यत्किमपि कार्यं करोति तर्हि तेन सन्तोषः तेन निश्चयेन किञ्चित् प्राप्तव्यः भवति. अतः सन्तोषः एव पुरुषस्य परं निदानम् अस्ति. अतः सर्वोऽपि जनः सुखाय सन्तोषाय च प्रयतते एव. उद्योगः, पत्नी सुतालयादयः सर्वे प्रयासाः च भवन्ति सन्तोषप्राप्तये. भवतु नाम एतत्. कश्चन मुख्यः प्रश्नः तु सन्तोषः कथं कुतः प्राप्यते इति. रुचिपूर्णभोजनात् सन्तोषः प्राप्यते इति चिन्तयति केचन. स्त्रीसङ्गात् अन्ये केचन सन्तोषम् अनुभवितुम् इच्छन्ति. भोगसाधनानां सङ्ग्रहात् कार्यानादि क्रयणात् च इतरे केचन सन्तोषं प्राप्तुम् ईहन्ते. स्थानमानादि प्राप्तितः सन्तोषः आसाद्यते इति भावयन्ति केचन. एवं सन्तोषप्राप्त्यर्थम् अनेकविधान् प्रयासान् कुर्वन्ति. किम् एतादृशैः सन्तोषः प्राप्येत? प्रायः न इत्येव उत्तरम्. एतादृशैः यः सन्तोषः प्राप्येत स तु क्षणिकः स्यात्. अतः तस्य प्राप्तितः न विशेषतृप्तिः. किञ्चित् अनन्तरं पुनः उद्बुद्धा भवति सन्तोषप्राप्तिच्छा. एतान् कार्यानादि वाहनानि वयं क्रीणीयाम. एवं भिन्नभिन्नवस्तूनां क्रयणेन एव अटनेन एते सर्वेपि यावन्तः सन्तोषाः अस्माभिः अनुभूयते ते सर्वेपि सन्तोषाः क्षणिकाः एव. पुनः सन्तोषप्राप्तिच्छा भवति. तदर्थं पुनरपि धावनम् अन्वर्तते. तस्मात् सिद्धं यत् सन्तोषः बाह्यवस्तु अनुबन्धवान् न इति. अतः एव कश्चन सुभाषितकारः वदति, आसन्नान् पुरतो भावान् दर्शयित्वा पुरः पुरः छागो हरितम् उष्णेव दूरं नीतोऽस्ति तृष्णया. छागो हरितमुष्ट्येव दूरं नीतोऽस्मि तृष्णया. एवं विधरूपेण वयं तृष्णां दर्शयित्वा किं वदामः, हरितं दूरं वयं नयेम इति एकः सुभाषितः वर्तते. सन्तोषस्य आश्रयभूमिः तु अस्मदीयं मनः एव. यदि मनः तृष्णाहीनं स्यात् तर्हि प्राप्येत सन्तोषः. तृष्णाहीनः भवेत्, वयं कामहीनाः इच्छाहीनाः इति भवति तर्हि निश्चयेन सन्तोषः पूर्णरूपेण सन्तोषं पूर्णरूपेण वयं प्राप्तुं शक्नुयाम. सर्वत्र सम्पदः तस्य सन्तुष्टं यस्य मानसं. सर्वत्र सम्पदः तस्य सन्तुष्टं यस्य मानसं. यस्य मानसः तत्र बुद्धौ मनसि हृदये च तृप्तिः भवति सः एव पूर्णरूपेण सन्तोषवान् जनः भवति इत्यस्य सुभाषितस्य आशयः अपि अयमेव. मनसः सन्तुष्टिः यदि स्यात् तर्हि जीवनमपि सन्तोषमयमेव भवेत्.
बाह्यसम्पदः सत्तायाम् असत्तायां वा सन्तुष्टान्तरङ्गस्य सन्तोषे न कोऽपि भेदः। सः पृच्छति मनसि च परितुष्टे को अर्थवान् को दरिद्रः। मनसि च परितुष्टे, यदि मनसि तृप्तिः भवति तर्हि कः अर्थवान् को दरिद्रः इति। मनसः सन्तोषस्य च महान् सम्बन्धः इत्यतः। एतयोर्मध्ये महान् सम्बन्धः अस्ति मनसः सन्तोषस्य च। धनादि भूयस्त्वेपि सन्तोषरहितजीवनं यापयतः सुखनिद्रां किं वदामः अनाप्नुवतः धनिकान् बहुधा पश्यामः। सहस्राधिककोट्यधिकरूप्यकाणि सम्पादयन्ति, सर्वविधानि अपि सौकर्याणि भवन्ति, सुखानि भवन्ति, भवनं भवति, किं वदामः कार्यानानि भवन्ति, तथापि सन्तोषहीनेन जनाः सर्वेपि सर्वत्र भ्रमन्तः। तादृशान् धनिकान् वयं सर्वत्र पश्यन्तः एव स्मः। अहन्यहनि भोजनाय कष्टम् अनुभवतां निर्धनानां सन्तृप्तं जीवनं सुखनिद्रा अवाप्तिं च बहुधा अक्षिसात् कुर्मः। तस्य कृते किमपि न भवति, समीपे किमपि न भवति, भवनं न भवति, कार्ये न भवति, सः निर्धनः भवति चेदपि किं करोति, सः सम्यक् यद् सम्पादयति तेन तदेव सम्यक्तया भुक्त्वा अनुभूय च सुखनिद्रां करोति। तादृशान् जनानपि वयं लोके पश्यन्तः स्मः। तदा हि सुभाषितं आत्माधीन शरीराणां स्वपतां निद्रया स्वया कदन्नमपि मर्त्यानाम् अमृतत्वाय कल्पते इति। मनसः सन्तोषः कथं प्राप्येत एतदर्थं सन्ति आमार्गाः। तत्तद् व्यक्तेः रुचेः अनुगुणं सन्तोषमार्गे भेदः भवितुम् अर्हति। तथापि सन्तोषकारणानि इत्थं सङ्ग्रहीतुं शक्यानि। अतृष्णतः अथ सेवातः दान यज्ञानात् ज्ञानात् च पश्यतु, दानात् यज्ञकरणात् एवमेव ज्ञानात् च पठनात् च वयं सन्तोषं प्राप्तुं शक्नुयामः। श्रमात् हृदयवैशाल्यात् सन्तोषः प्राप्यते ध्रुवं। निश्चयेन श्रमं कुर्मः, शारीरिकश्रमं कुर्मः, योगासनानि कुर्मः, एकैकम् आसनं कुर्मः, आसनसमनन्तरं यं सन्तोषं वयं प्राप्नुयामः तं सन्तोषं वयं कोट्यधिकरूप्यकाणि अपि सम्पाद्य किं वदामः प्राप्तुं न शक्नुयामः। अतः एतादृशरूपेण अपि योगासनानां माध्यमेन परिपूर्णं तत्र वयं सन्तोषं प्राप्तुं शक्नुयामः। एतेषामेव अंशानां सामान्या विवृत्तिः यथा तृष्णायाः स्वरूपविषये न अधिकम् उच्यते। अतृष्णता अत्र निरवधिः सा हविषा कृष्णवर्त्वा भूयः एव अभिवर्धते। पश्यतु, अत्र अतृष्णता अत्र निरवधिः, तृष्णायाः स्वरूपविषये नाधिकम् उच्यते। अतृष्णता अत्र निरवधिः सा हविषा कृष्णवर्त्मा इव भूयः एव अभिवर्धते तृष्णा। यदा वयं सर्पिः इत्युक्ते घृतम् अग्नौ स्थापयेम, किं भवति, अधिकम् अग्निः अधिकरूपेण तत्र ज्वलति एव। तादृशरूपेण तृष्णाः अपि अधिकाः भवन्ति। तत् सन्तोषः पूर्णरूपेण न आगच्छत्येव, सन्तोषं पूर्णरूपेण प्राप्तुं न शक्नुयाम एव। अत एव सुभाषितकारः कश्चन पृच्छति, तृष्णा खनिः अगाधेयं दुष्पूरा केन पूर्यते इति। तृष्णाखनिः अगाधेयं, तृष्णाखनिः गर्तः, एक किं वदामः अगाधः एव भवति खलु, तत् कृष्णा या वर्तते खलु, तत् तृप्तुमेव प्राप्तुं न शक्नोति। इच्छति शति सहस्रशः कोटिमीहते। पश्यतु, इच्छति शति सहस्रः कोटिमीहते कर्तुम्। एवमेव कोटियुतः अपि नृपोऽपि बत
चक्रवर्तित्वम् एवं तृष्णः शतम् आगच्छेत् सहस्रम् आगच्छेत् उत्तमं भवति सहस्रम् आगच्छेत् इतोपि दशसहस्रम् आगच्छेत् उत्तमं भवति कोटि आगच्छेत् इतोपि नृपत्वं यदि पदवी इत्यादिकं भवति उत्तमं भवति एवं तृष्णाः वर्धन्ते एव नृपत्वं प्राप्यापि पुनः अहं चक्रवर्ती भवितुम् इच्छामि इति पुनः तृष्णा वर्धते अतः यदि अधिकाः तृष्णाः भवन्ति तर्हि निश्चयेन तत्र सन्तोषम् इदमित्थतया प्राप्तुं न शक्नुयामेव इत्यादयः तृष्णाविषयकाः श्लोकाः सर्वैः अपि ज्ञायेरन् एव धनादीनां विषये इन्द्रियसुखादिविषये भोगसाधनादिविषये च अनासक्तिबुद्धिः करणीया एवं सर्वदा अधिकाः भोगं अधिकान् तत्र किम् अधिकाः तृष्णाः एवं वारं वारम् इच्छेम तर्हि तृष्णा इतोपि वर्धते अतः इन्द्रियनिग्रहशक्तिः अत्यन्त आवश्यकी भवति इन्द्रियनिग्रहं किं वदामः इन्द्रियाणां सर्वेषां निग्रहं कृत्वा वयं किं वदामः अतः एव हनुमतः मालां वयं धरामः एवमेव अय्यप्पमालां वयं धरामः किमर्थम् एतादृशरूपेण वयं धरेम मालाधारणेन अपि अस्माकं मनः अस्माकं बुद्धिम् अस्माकं हृदयं च नियन्त्रयितुं शक्नुयामः यत्र नियन्त्रणं भवति तत्र आनन्दः भवति अतः नियन्त्रणशक्तिः वर्धनीया तेनैव महान् सन्तोषः भवति इति अस्य किं विषयस्य श्लोकस्य च सारांशः अस्ति ते सर्वदा त्यक्तुं न शक्याः स्युः सर्वैः अपि तृष्णाः एवं भवन्ति खलु वाञ्छाः त्यक्तुं न भवन्ति किन्तु ध्यानं कुर्याम निश्चयेन वयं यदि प्रातः मध्याह्नं सायङ्कालं च अर्धघण्टां यावत् ध्यानं कृत्वा वयं किं कृतवन्तः किं कुर्वन्तः स्मः किं भावनिकाले करिष्यामः इति वयं चिन्तयेम तर्हि इन्द्रियनिग्रहशक्तिः वर्धते तेन सन्तोषमयम् अनुभवितुं प्राप्तुं च शक्नुयाम यावत् आवश्यकं तावदेव प्राप्य शिष्टस्य विषये निराकरणबुद्धिः दानबुद्धिः वा धर्तव्या दानकरणेनापि महान् सन्तोषः भवति धनसुखभोगादीनाम् अनुसरणं यावता वेगेन क्रियेत तावता एव वेगेन ते धनसुखभोगादयः पुरोधावन्ति छागस्य पुरतः स्थिता हरितमुष्टिः इव ते धावनश्रममात्रं तत्र भवति न तु फलप्राप्तिः यदि ते पूर्णेन मनसा निराकृताः स्युः तर्हि ते अस्माकम् अनुसरणं कुर्वन्ति यदि वयं किं सन्तोषः कथं भवति वयं पूर्णमनसा वयं सर्वाः अपि तृष्णाः त्यजेम तर्हि निश्चयेन अस्माकम् आत्मा अस्माकं शरीरं च तथा मनः च किं सन्तोषमयं भवति एवं सेवा निष्कामभावनया क्रियमाणं सर्वमपि सेवा एव निर्धनसेवा अस्वस्थसेवा अक्षरसेवा परिसरसेवा इत्यादयः एवञ्च सेवाः अनेकविधाः या सेवा यस्मै रोचेत सा तेन अनुष्ठेया सेवा कृता चेदेव तृप्तिः यावती सेवा तावती तृप्तिः यावती सेवा तावती तृप्तिः धनादिकं ये सम्पादयितुम् इच्छेयुः तेषामपि अन्तिमं लक्ष्यं तु जीवनसन्तृप्तिः जीवनसन्तुष्टिः एव सा एव सन्तृप्तिः धनादिकं विना अपि प्राप्यते सेवातः उद्योगादिभ्यः निवृत्तेः अनन्तरं सेवां करिष्यामि इति चिन्तयन्ति बहवः यावत् उद्योगात् निवृत्तिः स्यात् तावता शरीरशक्तिः अपि क्षीणा भवेत् शक्तेः अभावे सेवा कथं क्रियेत अतः तारुण्ये एव सेवाकार्ये प्रवृत्तिदर्शनं वरं यद्यत् सेवापदेन निर्दिश्यते तत्सर्वं सेवा न भवति अद्यत्वे विद्यासेवा नाम्ना बहवः विद्यालयान् चालयन्ति स्वास्थ्यसेवा नाम्ना अनेके वैद्यालयान् प्रवर्तयन्ति अत्र सर्वत्र प्रभूततया धनसम्पादनमेव लक्ष्यं भवति न तु सेवा सेवा तु व्याजमात्रं शिक्षकत्वेन सेवा कृता अधिकारित्वेन सेवा कृता इत्यादयः प्रयोगाः अपि श्रूयन्ते अत्रापि सेवापदं प्रयुक्तं वृत्तिपयादत्वेन पयादत्वेन एव वृत्तिरीत्या एव एतत् वाक्यं तत्र उपयोगं कृतं वर्तते एवं या वृत्तिः कृता तदर्थं यथोचितं वेतनं प्राप्यते एव तत्र का सेवा स्यात् तत्र सेवापदस्य अपमौल्यता सम्पादनम् एतत्
सेवा संस्थां चालयन्तः बहवः प्रभूतं धनं सम्पादयन्ति एतत्तु समाज किं वदामः लुण्ठनमेव इति केचन वदन्ति अपि। अतः सेवार्थम् आत्मनः संयोजनावसरे तस्याः संस्थायाः वास्तविकं स्वरूपम् अवश्यमेव अस्माभिः अवगन्तव्यं भवति। दान साहाय्ययोः न अर्थभेदः एतच्च साहाय्यं धनेन कायेन मनसा वचसा प्रतिभया अथवा भवितुम् अर्हति। एवमेव प्रतिफलम् अपेक्षां कृतं दानं साहाय्यं वा दानत्वेन साहाय्यत्वेन न परिगण्यते। अतः प्रतिफलापेक्षां विना दानमेव श्रेयसे। इत्युक्ते मित्राणि इदानीं तत्र संस्कृतभाषा या वर्तते खलु किं तस्याः उद्धरणाय वयं तनु मन धनं सम्पूर्णमपि समर्पयेम तर्हि तस्य विकासः यदि भवति संस्कृतभाषायाः विकासः संस्कृतभाषामाध्यमेन यावन्तः लोके जीवन्तः सन्ति तानपि वयम् उद्धरेम अस्माकं धनेन अस्माकं गुणेन अस्माकं समयेन। यद्यत् देवभाषा इदानीं तत्र क्षीयमाना केवलं ग्रन्थालय एव उपलभ्यमाना भाषारूपेण जायते इति कारणेन तत्र यत्र लोपः भवति यत्र अपात्रदानम् अस्माभिः न कर्तव्यं सपात्रदानं कृत्वा ये लोके समाजे संस्कृतभाषायाः सेवां कुर्वन्तः सन्ति वयं अन्नदानं महादानं विद्यादानम् अतः परम्। अतः अन्नेन क्षणिका तृप्तिः यावज्जीवन्तु विद्यया। ये विद्यां पठन्तः सन्ति संस्कृतभाषा अक्षराणि पदानि वाक्यानि ग्रन्थानि काव्यानि एवं तत्र वर्धयितुम् अन्यान् पाठयन्तु सिद्धाः सन्ति तेषां कृते यदि वयं साहाय्यं कुर्यामः धनरूपेण किं वदामः अस्माकं साहाय्येन केन प्रकारेण साहाय्यरूपेण यदि वयं तान् प्रेरयामः तत् साक्षात् सत्पात्रदानं भवति। यस्य जीवने यस्मिन् क्षणे यस्य आवश्यकता स्यात् तस्मै तदेव देयं। बुभुक्षितः अन्नदानात् सन्तुष्टः भवेत् न तु धनादि दानात्। कष्टग्रस्तः सान्त्वनवचनादीनां दानात् अपगतखेदः भवेत् न तु धनस्य वस्तुनः वा दानात्। कश्चित् दाता छात्राय स्यूतपुस्तकादिकं दत्वा पुण्यभाक् भवेत् अपरः अपि तस्मै छात्राय स्यूतादिकमेव यदि दद्यात तर्हि न किमपि प्रयोजनं। यः प्रीतिम् इच्छेत् तस्मै धनादिदानेन किं प्रीतिः एव देया तस्मै। सः केचन जनाः धनं न इच्छन्ति आनन्दम् इच्छन्ति प्रीतिम् इच्छन्ति प्रेम इच्छन्ति तादृशजनानां कृते वयं धनं दास्यामः तर्हि किं प्रयोजनम्। अतः यस्य कृते यद् आवश्यकं भवति तस्य कृते तद् वयं दास्यामः तर्हि ते सर्वेपि आनन्दम् अनुभूय सन्तोषम् अनुभूय अस्मान् किम् आशीर्वदन्ति। अतः ज्ञानवृद्धिः कौशलादिवृद्धिः वा सन्तोषस्य अपरं कारणं। ज्ञानं कौशलं वा भवति अनेकविधं। ग्रन्थादीनाम् अध्ययनात् अकृतपूर्वेषु कार्येषु प्रवर्तनात् कृतपूर्वेपि कार्ये अधिककौशलसम्पादनात् च मनसः सन्तोषः जायते। ज्ञानिनः एव ज्ञानाधारतः ज्ञानदातारः भवितुम् अर्हन्ति इति न। बालोऽपि ज्ञानहेतुः भवेत् शुकोऽपि भवेत् पामरः अपि भवेत् अचेतनः निसर्गः अपि भवेत्। यत्र उत्तमाः अंशाः स्युः ततः स्वीकारविषये संकोचः न कार्यः। अध्यापनमपि किञ्चन पवित्रं कर्तव्यं। विद्यालये नियुक्ताः एव अध्यापयितुम् अर्हन्ति इति नास्ति। सर्वेपि आत्मना ज्ञातान् अंशान् अन्यान् ज्ञापयितुम् अर्हन्ति एव। प्रतिफलापेक्षां विना यत् अध्याप्यते तत् श्रेयसे स्यात्। वृत्तिरूपेण अध्यापनम् अपि कश्चन पाठ्येतरान् विषयान् सदाचार आदीन् वा अध्यापयितुम् अर्हति। एवं वृत्त्यर्थं यत् अध्याप्यते तत्र कर्मकरत्वांशस्य एव प्राधान्यं भवति प्रायः। अध्यापनस्य अन्यत् वैशिष्ट्यं नाम अध्यापनात् अध्यापयितुः ज्ञानस्य विस्तारः भवति। वस्तुतः अध्ययनकाले यावत् अधीतं स्यात् ततोपि अधिकम् अधीयते अध्यापनकाले। अध्यापनमपि ज्ञानदानरूपम् इत्यतः ज्ञानविस्तारः परोपकारः पुण्यं चेति फलत्रयं प्राप्यते ततः। एवं षड् श्रमः द्विविधः। स्वनिमित्तकः
परनिमित्तकः चेति परनिमित्तकः श्रमः सेवा इत्यतेन इत्येतेन संगृहीतः भवेत्। स्वनिमित्तकः श्रमः अपि सन्तोषं ददाति। स्वशब्देन पत्नी सुत ज्ञाति बान्धवादयः उपसंगृह्यन्ते। एते च आत्मनो भिन्नाः इत्यतः एतदर्थं कृतः श्रमः अपि परार्थकः एव भवति। तत्त्वतः अतः एव सन्तोषस्य प्राप्तिः भवति लोभमोहादिकं विना क्रियमाणः स्वजनलाभोद्देशकः श्रमः अपि सामान्यं सन्तोषं दद्यात् एव। हृदयवैशाल्यं हृदयं विशालं यदा भवेत् तदा सर्वेषु अपि प्रीतिं दर्शयितुं समर्थाः भवेम वयं। प्रीतिवात्सल्यादयः यावत् वितीर्यन्ते तावत् अस्माभिः प्रतिप्राप्यन्ते। अस्माभिः हृदयवैशाल्यम् आधिक्येन चिन्तनीयं। हृदयवैशाल्ये सति स्वार्थ असूया मोहादयः क्षीणतां यान्ति। अस्माकम् अपि विकासः भवति। ततः अन्येषां दुःखकष्टवेदनादीनाम् अवगमनमपि हृदयवैशाल्यात् एव जायते। अन्येषां कष्टादीनां ज्ञानतः स्वस्य कष्टादीनां गौणता भवति। अन्येषां कष्टादीनां तत्र ज्ञानतः स्वस्य कष्टादीनां गौणता भवति। अतः कष्टादयः अस्मान् आधिक्येन न बाधन्ते। अन्यच्च प्रीति स्नेहादयः यदा वितीर्यन्ते तदा अन्ये अपि अस्माकं कष्टस्य निवारणे साहाय्यं कुर्वन्ति इत्यतः सन्तोषप्राप्तेः आधिक्यं स्यात् जीवने। यद्यपि उपरि विशदतार्थं तत्र विशदता अर्थं केचन बिन्दवः उक्ताः। तत्र ज्ञानाय केचन बिन्दवः उक्ताः, उपरि ज्ञानाय केचन बिन्दवः उक्ताः। तथापि तेषां सर्वेषां सारः तु एकः एव, अन्येषां साहाय्यार्थं प्रयासः क्रियताम् इति। सन्तोषं जनेत् प्राज्ञः तदेव ईश्वरपूजनम्। सन्तोषदानम् इत्यत्र दानस्य पात्रता यावत् ततोपि अधिका पात्रता भवति प्राप्तेः। अत्र निदर्शनरूपेण एकां लघुकथां पश्यामः तावत्। काचित् कार्यशाला भागग्राहिणः उद्दिश्य प्रवचनकारः उक्तवान्, अहं सर्वेभ्यः एकैकं फूद्रं बेलून् ददामि। तदुपरि सर्वेण अपि स्वस्य नाम लेखनीयं। ततः तान् संगृह्य अहं पार्श्वस्थे प्रकोष्ठे स्थापयिष्यामि इति। सर्वे एतं प्रस्तावम् अनुमतवन्तः। सर्वेभ्यः फूद्गाः दत्ताः। सर्वैः तदुपरि नाम लिखितं। सर्वे फूद्गाः प्रतिसंगृहीताः पार्श्वप्रकोष्ठे स्थापिताश्च। ततः प्रवचनकारः अवदत्, पार्श्वप्रकोष्ठं गत्वा स्वनामसहितः फूद्गः सर्वैः अपि सङ्ग्रहणीयः। तदर्थं 5 निमेषात्मकः कालावधिः इति। सर्वे प्रकोष्ठं प्राविशन् उपरि डयन्ते फूद्राः। उपरि डयन्ते फूद्राः। फूद्राः इत्युक्ते बेलून्स्। सर्वेपि स्वनामसहितस्य फूद्रस्य अभिज्ञाने ग्रहणे च प्रवृत्ताः। स्वनामयुतस्य फूद्रस्य अनुसरणे उद्युताः। ते अन्यं पातितवन्तः, नोदनेन निवारितवन्तः, पतितस्य उपरि पदं स्थापितवन्तः च, परस्परं निन्दन्तः तर्जयमानाः च ते धावितवन्तः। प्रकोष्ठे महान् कोलाहलः, आक्रोश रोषावेशादयः च। 5 निमेषानाम् अनन्तरं प्रवचनकारः पुनः वदतु, पुनः अन्यम् अवसरं ददामि। एतदवसरे स्वनामयुतः एव फूद्गः गृहीतव्यः इति नास्ति। यत् दृश्यते तत् गृह्यताम्। तदुपरि यस्य नाम स्यात् तस्मै तत् दीयताम् इति। निमेषाभ्यन्तरे एव सर्वेषां हस्ते स्वनामयुक्तः फूद्रः आसीत्। सन्तोषप्राप्तये अन्यस्मै अवसरः दत्तः चेत् अस्माभिः अपि अप्रयत्नेन सन्तोषः प्राप्यते एव। अस्माभिः अपि अप्रयत्नेन सन्तोषः प्राप्यते एव इत्यस्य अवगमनाय इतोपि उत्कृष्टम् उदाहरणं किम् अन्यत् आवश्यकं?
सन्तोषप्राप्तिः एव सर्वेषां जीवनस्य लक्ष्यं स्यात्। तत् अभावे तु मानवजीवनं नीरसं स्यात्। किन्तु स च सन्तोषः अन्यस्मै सन्तोषस्य दानात् उत्पन्नः यदि स्यात् तर्हि तस्य परमोत्कृष्टता। वयं सन्तुष्येम सन्तोषयेम च अथवा सन्तोषनात् सन्तुष्येम। एतादृशरूपेण सन्तोषस्य वैशिष्ट्यं माहात्म्यं च वर्तते मित्राणि। अतः वयं सन्तोषम् अनुभवेम, सन्तोषेण संस्कृतसम्भाषणं कुर्याम। संस्कृतसम्भाषणमाध्यमेन एकम् आनन्दमय सन्तोषमय लोकं स्रष्टुं प्रयत्नं कुर्याम इति उक्त्वा अहं मा वाणीतः विरामं स्वीकरोमि। अत्रैव अयं कार्यक्रमः समाप्तः भवति। धन्यवादः। सदा पश्यन्तः एव भवन्तु। संस्कृतभाषां च सर्वदा प्रेरयन्तः, प्रचोदयन्तः, प्रोत्साहयन्तः एतान् सर्वानपि सन्देशान्, आदेशान्, उपदेशान्, मार्गदर्शनान् च सर्वेभ्यः वितरन्तः वयम् अग्रे गच्छेम इति उक्त्वा विरमामि। धन्यवादः। नमस्ते।